हरि ओं नमांसि भूयांसि सर्वेभ्यः वन्दनानि। अद्य मम नाम मुरळीश्यामः। अहं सर्वकारीयसंस्कृतमहाविद्यालये सहायकाचार्यपदे ज्योतिषविभागे नियुक्तः अस्मि। अहम् अद्य भारतीयज्ञानपरम्परायाः अपि च ज्योतिषशास्त्रस्य दशायाः विचारे किञ्चित् वक्तुम् इच्छामि। यन्मे छिद्रं मनसो वाचः सरस्वती मन्यमन्त जगाम इति अथर्ववेदस्य कश्चन मन्त्रः। भारतीयानां ज्ञानस्य विषये अतीव रुचिः वर्तते। 14 विद्यास्थानानि उपवेदाः दर्शनानि शास्त्राणि कृषिशास्त्रं शिल्पशास्त्रं वास्तुशास्त्रं नाट्यशास्त्रं सङ्गीतशास्त्रं जलशास्त्रं साहित्यशास्त्रं भारतीयमानकालपद्धतिः वैद्यकीयशास्त्रं वास्तुविद्या लोहशास्त्रं जैविकविषयेषु संरक्षणम् अथवा रसायनशास्त्रम् एतादृश भारतीयविद्याः मातृकासंरक्षणम् इत्यादयः भारतीयज्ञानपरम्परायाः संरक्षणार्थम् अन्तर्गताः विषयाः भवन्ति। NEP मध्ये 4.27 धारायां माध्यमिकस्तरे भारतीयज्ञानानां क्रियान्वयनं करणीयम् इति कथितमस्ति। Knowledge of India will include knowledge from ancient India and its contribution to modern India and its success and challenges, and a clear sense of India's future aspirations with regard to education, health, environment, etc. एवं रूपेण कथितमस्ति। भारतीयज्ञानपरम्परायां प्राचीनभारतीयज्ञानम् आधुनिकभारतीयज्ञानं च अन्तर्भवति। विश्वस्य अतिप्राचीनसभ्यतायाः मानवसभ्यतायाः संस्कृतेश्च आलयः शक्तिकेन्द्रं च भारतमेव वर्तते। अत्रत्य जनाः सर्वे जनाः सुखिनो भवन्तु इति कथयन्ति। अस्य संरक्षणार्थं भारतीयज्ञानपरम्परायाः संरक्षणार्थं AICT द्वारा एकः विभागः प्रारब्धः वर्तते। आधुनिकशिक्षाक्षेत्रे 57 विश्वविद्यालयाः सन्ति। तत्र IIT 23 विश्वविद्यालयाः भारतीयज्ञानपरम्परायां तत्र 23 विश्वविद्यालयेषु 8 विश्वविद्यालये कार्यरताः सन्ति। केन्द्रीयविश्वविद्यालयाः 54 सन्ति। तत्र 26 विश्वविद्यालयेषु भारतीयज्ञानपरम्परायाः विचारे कार्यं प्रचलति। राज्यस्तरीयविश्वविद्यालयेषु 90 विश्वविद्यालयाः प्रचलति भारते वर्तते। तत्र 37 विश्वविद्यालये भारतीयज्ञानपरम्परायाः कार्यं भवति। एवं 21,400 स्वायत्तविश्वविद्यालयाः सन्ति। स्वायत्तविश्वविद्यालये 88 स्वायत्तविश्वविद्यालये भारतीयज्ञानपरम्परायाः विचारे कार्यं प्रचलति। किमपि वा कार्यं प्रचलति। एवम् आहत्य 59,200 विश्वविद्यालयेषु कार्याणि प्रचलन्ति। एवं तत्र इतोपि कार्याणि कर्तव्यानि सन्ति। कथञ्चित् इत्युक्ते BA म्यूसिक् इत्यादि कश्चन पठति, तस्य कृते सङ्गीतरत्नाकर रागविपोध सङ्गीतपारिजात्यादयः ग्रन्थाः पाठनीयः समायोजनीयः समावेशनीयः। अपि च इदानीं कश्चन BA फिलासफी पठति, तस्य कृते द्वैताद्वैतादिदर्शनानां पाठनं कर्तुं शक्यते। कदाचित् BA फिसिकल् एजुकेशन् कश्चन पठति, तस्य कृते हठयोगप्रदीपिका पातञ्जलयोगदर्शन योगवासिष्ठ अमृतसिद्धि दत्तात्रेययोगशास्त्रादि शार्ङ्गधरपद्धति कळरिपैट् इत्यादि पाठयितुं शक्यते। एवं BA हानर्स् पठति, चाणक्यस्य अर्थशास्त्रम् अथवा जियोग्रफी इत्यादिषु BA MA जियोग्रफी इत्यादिषु बृहत्संहिता मेघसन्देशादि संस्कृतसाहित्ये जियोग्रफी विषयाः सन्ति एव। पुनः पब्लिक् एड्मिनिस्ट्रेशन् इत्यादि यः पठति, मनुस्मृति धर्मस्मृति धर्मशास्त्रम् इत्यादि गौतमधर्मस्मृति याज्ञवल्क्यधर्मस्मृति इत्यादि पाठयितुं शक्यते, समावेशयितुं शक्यते। अपि च हिस्ट्री इत्यादि पठति कश्चन, तस्य कृते पुराण रामायण महाभारतादयः योजयितुं शक्यते। बोटनी इत्यादयः विषयाः संहितायां वर्तन्ते एव। इदानीं BA BSc MSc मैथमेटिक्स् इत्यादि पठन्ति, तेषां कृते बीजगणित रेखागणित लीलावती इत्यादयः ग्रन्थाः तन्त्रसङ्ग्रहादयः ग्रन्थाः समावेशयितुं शक्यते।
एवं 64 फेशन् डिसैन् मध्ये अन्तर्भवितुं शक्यते। जियोग्रफि इत्यादिषु मेघसन्देशः अथवा हिस्ट्रि रामायणमहाभारतादयः। इंजिनियरिङ्ग् मध्ये यन्त्रसर्वस्व भारद्वाजमहर्षेः, पुनः अंशुमत्तन्त्रम् इति अस्ति भारद्वाजस्य, शक्तिमत्सूत्रम् इति अगस्त्यस्य वर्तते, समराङ्गणसूत्रधारा इति भोजस्य, व्योमयानतन्त्रम् इत्यादि वर्तते। पुनः टौन् प्लानिङ्ग् इत्यादि अथवा आर्किटेक्चर् इत्यादि ये पठन्ति तेषां कृते वास्तुशास्त्रं, काश्यपशिल्पशास्त्रं, मयमतं, किरणागमं, मानसारं, निषादचन्द्रिका, समराङ्गणसूत्रधारः इत्यादयः ग्रन्थाः समावेशयितुं शक्यते। फार्मसी मेडिसिन् मध्ये आयुर्वेदादीनां ग्रन्थाः सन्ति। एवं भारतीयानां ज्ञानं बहवः ग्रन्थाः वर्तन्ते, एतत् आधुनिकग्रन्थेषु समावेशयितुं शक्यते। एवं इंडियन इंस्टिट्यूट ऑफ टेक्नोलॉजी गांधीनगर, नेशनल इंस्टिट्यूट ऑफ कैलिकट केरला, IIT मण्डी इत्यादिषु, इंडियन इंस्टिट्यूट ऑफ टेक्नोलॉजी तिरुपति इत्यादिषु अपि भारतीयज्ञानपरम्परायाः विषये अध्ययनं भवति। तत्र सर्वत्र आभारते भारतस्य ज्ञानम् इति पर्यावरणं, शिक्षा, स्वास्थ्यम्, आदिवासी, नृवंश अथवा औषधप्रदाः, वनप्रधानं, पारंपरिक जैविकसस्यसंवर्धनं, प्राकृतिककृषि, नवजातीनां जनजातीनां विज्ञानं, भाषाविज्ञानं, साहित्य, क्रीडा, शासनं, राजनीति, संरक्षणम् इत्यादिषु अनेकविषयेषु समावेशनं कृत्वा पठन्ति च। मम विषयः अस्ति ज्योतिषं। तत्र वेदाङ्गेषु ज्योतिषम् अन्यतममस्ति। जातकगोलनिमित्तप्रश्नमुहूर्ताख्यगणितानामानि अभिदधतीः षडङ्गानि आचार्ये ज्योतिषे महाशास्त्रे इति ज्योतिषस्य षडङ्गानि भवन्ति। तत्र गणितशास्त्रे द्वैविध्यं भवति। गोलो गणितं चेति द्वितीयं खलु गणितसंहिते स्कन्धे गोलविज्ञानं गणितसंहिता। होरायां च जातक निमित्त प्रश्न मुहूर्त इत्यादयः होराशास्त्रे भवन्ति। संहितायां जनपुष्टिक्षयवृष्टिद्विरदतुरङ्गादि सकलवस्तूनां केतुल्कादीनां च उदितं संहितास्कन्धे इति उक्तं। तत्र होराशास्त्रे राशिप्रभेदवियोनिजन्माध्याय, सूतिकाध्याय, अरिष्टाध्याय, आयुर्दशाध्याय, दशान्तर्दशाध्याय, अष्टकवर्गाध्याय, कर्मजीवाध्यायः, राजयोगाध्यायः, नाभसयोगाध्यायः, चान्द्रयोगाध्यायः, द्विग्रहयोगाध्यायः, प्रावृज्ययोगाध्यायः, ऋक्षशीलाध्यायः, राशिशीलाध्यायः, ग्रहदृष्टिफलाध्यायः, ग्रहराशिशीलाध्यायः, भावफलाध्यायः, आश्रययोगाध्यायः, प्रकीर्णाङ्कयोगाध्यायः, अनिष्टाध्यायः, स्त्रीजातकाध्यायः, निर्याणाध्यायः इत्यादयः अध्यायाः बृहज्जातके वर्तते। एवमेव इतरग्रन्थेषु अपि भवन्ति। तत्र अहं विंशोत्तरीदशायाः विचारे कानिचन वाक्यानि इदानीं प्रस्तौतुम् इच्छामि। विंशोत्तरीदशा, अष्टोत्तरीदशा, वराहमिहिरदशा, योगिनीदशा इति नानाप्रकारकाः दशाः इदानीम् आभारते वर्तन्ते। परन्तु आभारते सामान्यतया सर्वे विंशोत्तरीदशामेव स्वीकुर्वन्ति किल। दशायाः एतस्य वर्षाधिपत्ये ग्रहाणां समाकालत्वं नास्ति। सूर्यस्य कृते 6 वर्षाणि, चन्द्रस्य कृते 10 वर्षाणि इत्यादयः विभिन्नाः। तर्हि एवं विचारसङ्कल्पः कथम् आगतम् इति। तर्हि VKP पदवाड् महाशयस्य शुद्धदृग्गणितग्रन्थे अस्य उपपत्तिसूचना कश्चन श्लोकः अस्ति। अस्य व्याख्यानं प्रोफेसर् श्रीधरन् आचार्येण मह्यं पाठितमस्ति। मम मामकीनम् उपायम् एतत् नास्ति। यदा अहम् इतः परं वक्ष्यामि, एतत् सर्वम् आचार्येण मह्यं बोधितं, मलयाळभाषायां बोधितमस्ति। अहं संस्कृतेन केवलं प्रस्तुतिं कर्तुम् इच्छामि, तावदेव। तत्र युक्तिः प्रोफेसर् श्रीधरन् आचार्यस्य अहम् इदानीं भवतां समीक्षे एतत् वक्तुमिच्छामि। प्रोफेसर् श्रीधरन् आचार्यस्य विषये वाक्यद्वयं वक्तुम् इच्छामि। आचार्यः श्री शङ्कराचार्य संस्कृतकला विश्वविद्यालये डीन् पदव्यां, पुनः डैरेक्टर् पदव्यां, निर्देशकपदव्यां च आसन्। साहित्यविभागे प्रोफेसर् आसन्। बहु पण्डिताः आसन्। इदानीमपि सन्ति। इदानीं पय्यन्नूरु प्रदेशे सन्ति। अस्तु, तर्हि आचार्यम् अभिवन्द्य अहम् अग्रे वदामि। विंशोत्तरीदशायाः कृते पूर्णायुर्दशा, चन्द्रनक्षत्रदशा इत्यादि एतस्य नामधेयम् अस्ति। मनुष्यस्य परमायुः 20-100, पुनः 5 रात्रयः इति वराहमिहिराचार्येण बृहज्जातके उक्तम्। तर्हि अस्य 9 विभागः क्रियते चेत् एकस्य कृते किं भवति? 13 वर्षाणि 4 मासाः आगच्छति।
एतत् प्रत्येकस्य ग्रहस्य कृते दशा वास्तविकतया भवेत्, परन्तु तत्र किं भवति, परस्परहृतौ इति एकः सूत्रः अस्ति। ग्रहाणां मध्ये परस्परहरणकारणात् दशा एतस्याः दशा न्यूना भवति। एतत् कथम् इति इदानीं वक्तुम् इच्छामि। तर्हि आदौ कस्य विंशोत्तरीदशा कथम् इति अहम् लघुवाक्येषु वदामि। सूर्यः कृत्तिका उत्तरफल्गुणी उत्तराषाढा नक्षत्रे यस्य जाता तस्य कृते सूर्यदशा आदौ भवति। रोहिणी हस्ताश्रवणा मध्ये यस्य जन्म अभवत् तस्य कृते चन्द्रस्य दशा आदौ भवति। एवं क्रमेण मृगशीर्ष चित्रधनिष्ठायां कुजस्य दशा, आर्द्रा स्वाति शतभिषज् मध्ये राहुदशा, पुनर्वसु विशाखा पूर्वभाद्रपदा नक्षत्रे जन्मजातानां कृते गुरुदशा, पुष्यानुराधा उत्तराभाद्रदशा मध्ये जातानां शनिदशा, आश्लेषा ज्येष्ठा रेवत्यां जातानां बुधदशा, अश्विनी मखा मूला मध्ये जातानां केतुदशा, भरणी पूर्वफल्गुनी पूर्वाषाढे जातानां शुक्रदशा। अस्तु, इदानीम् एतस्य रहस्य ज्ञानार्थं पुनः एकम् उच्चस्थानानि नीचस्थानानि अपेक्षन्ते। एतत् सर्वदा मनसि स्थापयन्तु। उच्चस्थानानि कानि भवन्तः जानन्ति एव। सूर्यस्य उच्चराशिः मेषराशौ भवति, दशमे अंशे अश्विनी नक्षत्रे भवति। चन्द्रस्य वृषभराशौ कृत्तिका नक्षत्रे भवति, वृषभराशौ तृतीये अंशे। कुजस्य मकरराशौ 28 अंशे धनिष्ठा नक्षत्रे भवति। बुधस्य कन्या राशौ 15 अंशे हस्ता नक्षत्रे भवति। गुरोः कर्कराशौ 5मे अंशे पुष्य नक्षत्रे भवति। शुक्रस्य उच्चस्थानं मीनराशौ 27 अंशे रेवत्यां भवति। शनिः तुलाराशौ 20 अंशे स्वात्यां भवति। एतावत् सर्वदा मनसि स्थापनीयम्। तर्हि इदानीं पूर्वम् एकम् अहं टिप्पणीम् उक्तवान् यस्य नक्षत्रस्य एतद्। अस्तु, तर्हि इतः परं कार्यम् अस्ति। अत्र केचन नियमाः सन्ति। किम् अस्ति, गोलग्रहौ पुनः ताराग्रहौ पुनः एतत् राहुकेतुतमो ग्रहौ, सूर्यचन्द्रौ गोलग्रहौ भवतः। गोलग्रहाणाम् आधिपत्युक्तनक्षत्रेषु यदि अन्यस्य च गोलग्रहः अत्युच्चस्थानं भवति तर्हि गोलग्रहस्य दशायाः अर्धभागः अन्यस्य गोलग्रहस्य कृते देयः। एवं ताराग्रहाणाम् आधिपत्ययुक्तेषु नक्षत्रेषु यदि कश्चन अन्यस्य ग्रहस्य उच्चस्थानं भवति तर्हि ताराग्रहः, यः ताराग्रहस्य दशा अस्ति सः यस्य उच्चस्थानं भवति तस्मै चतुर्थांशः देयः। एतद् अस्य नियमः। तर्हि अत्र कारिका एवं वर्तते, भास्करार्धं सुधाभानोर्लभेत्। तर्हि किम् अस्ति, भास्करस्य अर्धभागं सुधाभानोः लभेत्। कथं कृत्तिका उत्तरफल्गुनी उत्तराषाढा इति नक्षत्रत्रयम्। अस्तु, तर्हि एतेषु कस्य उच्चस्थानमस्ति, नाम कृत्तिका नक्षत्रे चन्द्रस्य उच्चस्थानं भवति। तदर्थं सूर्यस्य अर्धदशा चन्द्रस्य कृते गच्छति। चिन्तयन्तु, सूर्यस्य अर्धदशा चन्द्रस्य कृते गच्छति। तर्हि सूर्यस्य नक्षत्र कृत्तिका उत्तरफल्गुणी उत्तराषाढ नक्षत्रे चन्द्रस्य उच्चस्थानम् अस्ति इत्यतः अर्धं गतं। सूर्यस्य उच्च अंशः कति, सूर्यस्य आयुः सम्पूर्णदशाकालानि कति इत्युक्ते 13.4 मासः। 13 वर्षाणि 4 मासाः इति अस्माभिः विभाजनं कृत्वा प्राप्तं। तस्य अर्धभागः नाम 6 वर्षाणि 8 मासाः कः स्वीकरोति, चन्द्रस्य कृते गच्छति। अस्तु, तथा गच्छति चेत् चन्द्रस्य कृते इदानीं किम् अस्ति, 13 वर्षाणि 4 मासाः, सूर्यस्य 6 वर्षाणि प्राप्य तत्र 20 वर्षाणि चन्द्रस्य पार्श्वे भवति, सूर्यस्य कृते 6 वर्षाणि भवन्ति। पुनः षण्मासाः किमपि अवशिष्टानि भवन्ति। एवं षण्मासाः अवशिष्यते चेत् षण्मासाः अन्यस्य देयमस्ति, तदग्रे विशदतया वदामि। एवं चन्द्रस्य अर्धभागं सः बुधस्य कृते ददाति। किमर्थम् इत्युक्ते चन्द्रनक्षत्रेषु कस्य उच्चस्थानम् अस्ति, चन्द्रस्य हस्तानक्षत्रे तत्र किं भवति, बुधस्य परमोच्चस्थानं। तर्हि हस्ता रोहिणी श्रवण चन्द्रस्य दशा यत्र प्रारम्भः भवति, हस्तानक्षत्रे बुधस्य उच्चस्थानम् अस्ति इत्यतः बुधस्य कृते अर्धं ददाति। 20 वर्षाणि बुधस्य पार्श्वे आसीत् इदानीं, तर्हि तद् अर्धं 10 वर्षाणि एव भवति। एवम् अत्र महत् विज्ञानम् अस्ति ज्योतिषशास्त्रे इति उक्त्वा तत्र वैज्ञानिक आधारः अस्ति। प्रत्येकस्य कारणस्य कृते वैज्ञानिक आधारः अस्ति, वयं न जानीमः।
एवमुक्त्वा आचार्यं च अभिवन्द्य सर्वेषां नमस्कृत्य विरम्यते मया। धन्यवादः।